जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स न पश्यदति दुर्गाणि विश्वा नावेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनी कर्म फलेषु जुष्टा दुर्गां देवी गुं शरणमहं प्रपत्ये सुतरसि तरसि नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातो कायतनयाय शय्यो विश्वानि नो दुर्गः जातवेदः सिन्धुं न नावा दुरितातिपर्षि अग्ने अत्रिगण्मनसा गृणानो स्माकं बोध्यविता तनूना प्रितनाचितगुं सहमानमुग्रमग्निगुं भुवेम परमा सदस्थात स न पश्यदति दुर्गाणि विश्वा क्षामत्तेवो अतिदुरितात्यग्निः रत्नोषि कमीड्यो अध्वरेषु सना च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्मास्मक्तं च सौभगमाय च स्वा गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्टमभिसंवसा नो वैष्णवीं लोक इह मादयन्ता कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् Shabbat.